विष्णुसहस्रनामस्तोत्रम् हरिः ॐ। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। व्यासं वसिष्ठनप्तारं शक्रे पौत्रमकल्मषं पराशरात्मजं वन्दे शुक्तारं नचोदितिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने क्षणेकरूपरूपाय विष्णवे सर्वविष्णवे। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानां आदिभूताय भूकृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायनोवाच श्रुत्वा धर्मानशेषेण भावनानि च सर्वशः युधिष्ठिरशान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वा केवलं पलायनं सुबन्तः कं कमर्चन्तः प्राप्नुयात्मानवासुहम्। ओ धर्म सर्वधर्माणां भवतः परमो मतः किं जपनुच्यते जन्म संसारबन्धनात्। श्रीभीष्मोवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं सुवर्णाम सहस्रेण पुरुषः शतकोत्थितः तमेव चार्चया नित्यं भक्त्या पुरुषमव्ययम्। ध्यानं सुवर्णमस्यंश्च यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम्। लोकाध्यक्षं सुवन्नित्यं सर्वदुःखातिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम्। लोकनाथमद्भुतं सर्वभूतभगोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः। यद्भक्त्या पुण्डरीकाक्षं स्तवेरचनरसदा परमयो महत्तेजः परमयो महत्तपः परमयो महद्ब्रह्म परमयपरायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम्। दैवतं देवतानां च भूतानां यो व्ययः। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्य च प्रलयं यान्ति पुनरेवायुगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं नारायणं योगिर्विद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। विष्णु सहस्रनाम। ॐ विश्वस्मै नमः।
हरिः ओम्। ॐ विश्वं विष्णुवषट्कारो भूतभव्यमभत्प्रभुः भूतकृद्भूतकृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च भूतानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षरमेव च योगयुगविदां नेता प्रधानः पुरुषेश्वरः नारसिंहबभुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवस्थानुभूतादिव्ययः सम्भवो भावनं भर्ता प्रभवः प्रमदेश्वरः स्वयंभू शम्भुरादित्या पुष्कराक्षो मखास्वरः अनादिनिधुनोद्धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मदप्रभुः विश्वकर्मा मनुष्यष्टा स्थविष्ठस्थविदोद्रुवः अग्राय शाश्वतः कृष्णो लोहिताक्षकतर्दनः प्रमोदश्रेकबुधाम पवित्रं मङ्गलं पदम् ईशानं प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो गर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धर्मे मेधावी विक्रमः अनुतमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुयश शरणं शर्मं ईश्वरेता प्रजाभवः संवत्सरो व्याल प्रतज्ञा सर्वदर्शनः अध सर्वेश्वर सिद्ध सिद्धि सर्वादिरक्षितः वृषाकपिलमय्यात्मा सर्वयोगविनिःसृतः वसुमनः सत्यः समात्मा समितः समः अमोघो पुण्डरीकाक्ष विषकर्मा वृषाकृतिः रुद्रा बहुशिरा बभ्रो विश्वयो निःश्रुतिस्रवाः अमृतशाश्वतस्थाणुर्भरारोपमघातवाः सर्वदा सर्वविद्धानो विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षासुराध्यक्ष धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्दिवश्चतुर्दष्टश्चतुर्भुजः भ्रातृ भोजनं भोक्ता सहिष्णुर्जगदाभिजः अनमो विजयो चेता विश्वयोनिं पुनर्वसुः भुवेन्द्रो वामः प्रांशो धर्मोऽसुचिरोज्जितः आदिन्द्रः सङ्ग्रहः सर्वो हृदात्मान्यमह्यमः वेदो वैद्यः सदा योगी विरभामानवमधुः अतीन्द्रियमहामायो महोत्साहमहाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्वितीय अनिर्देशवो श्रीमान् मेयात्मा महादिर्विजय महेश्वासो महे भर्ता श्रीनिवासः सतां गतिः अनिरुद्धसुरानन्दो गोविन्दो गोविदाम्पतिः मयेर्चेदमनो हंसा सुपर्णो भूयो गौतमः हिरण्यनाभसुतपा पद्मनाभः प्रजापतिः
अमृतो सर्वभृक्सिंह सन्दाता सन्धिमान् स्थिरः अजो दुर्मत्सर शास्त्रा विसुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषास्त्रज्ञे आचस्पतिरुदारतीः अग्रणिगामणि सीमां यायो नेता समेदनः सहस्रमूर्ता विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्ता संक्रमर्दनः संवर्षको वन्मे रवियोधरणिधरः सुप्रसाद प्रसन्नात्मा विश्वदृग्विश्वदिग्विभुः सकर्ता सत्कृता साध्योर्जयो नारायणनरः असंख्येयो प्रमेयात्मा विशिष्टाशिष्टकृच्छुचिः सिद्धार्था सिद्धसङ्कल्पा सिद्धिदा सिद्धिसाधनः वृषाये वृषभो विष्णुर्वृषभ्रह्मा वृषोदरः वर्धनो वर्धमानश्च विविक्ताश्रुतिसागरः सुयोरुद्धरो वाग्मे महेन्द्रो वसुधो वसुः निकरूपा बृहद्रूपा सिद्धिविष्टप्रकाशनः ओजस्तेजोदुतिधरः प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रः चन्द्रांशो भास्करोद्युतिः अमृता सुद्भवो भानु ससर्विन्दु सुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्यावबन्धाः पवनः पावनोन्नलः कामकामकृत्कान्तः कामकामप्रदः प्रभुः युगादिकृजुगाभक्तो नैवमायो महासनः आदृश्यो व्यक्तरूपश्च सहस्रातितन्मान्त्रजिते ईश्वो विशिष्टशिष्टेष्ट श्रीखण्डेन स्वदृशः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः गतितः प्राणः प्राणगोपासभानुजः अम्बानिधिरधिष्ठानः मत्प्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानो राजिदेवः पुरन्दरः अश्वत्थारणस्तारसुरसौवीर्यनेश्वरः अनुकूलसखा भक्ता अग्निपद्मनिरीक्षणः पद्मनाभोरविन्दाच पद्मगर्भः शरीरकृतः महागीर्तवृद्धात्मा महाश्वगरुडध्वजः अतुलशरभो भीमः समयज्ञोर्हविर्हरिः सर्वलक्षणलक्षणो लक्ष्मीवान् समित्यञ्जयः भिक्षारो रोहितो मारो हेतुदामोदरसः महीधरमहाभागो वेगवानागितासनः उद्भवक्षवणो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थान संस्थानस्थानो ध्रुवः परघे परमस्पष्ट सुष्टपुष्ट सुप्रेक्षणः रामो विरामविरतो नागो निर्यो नयोन्नयः
वीरशक्तिमतां श्रेष्ठो धर्मविदुत्तमः वैकुण्ठपुरुषः प्रणवपृथुः हिरण्यगर्भशत्रुघ्नो व्यापो वायुरध्वक्षजः ऋतुसुरसनकालः परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थानो प्रमाणबीजमव्ययम् अध्वनत्व महापुरुषो महाभोगो महाधनः अनिर्णस्थविश्वो भूर्धर्मयूपो महामखः नक्षत्राणि नक्षत्रे क्षमक्षामसमेघनः यज्ञयुज्वमयज्ञश्च क्रतुसत्त्वं सतां गतिः सर्वदर्शे विमुक्तात्मा सर्वज्ञानमुत्तमम् सुब्रता सुमुखा सूक्ष्मा सुभसा सुखदा स्रृत मनोरोजिता क्रोधो वीरबाहुर्विधारणः स्वापनस्वसो व्यापे नैकात्मा नैककर्मकृत वत्सरो वत्से रत्नगर्भो धनेश्वरः धर्मकृद्धर्मे सदसक्षरमक्षरम् अभिज्ञानसहस्रांशोर्विधाता कृतलक्षणः गभस्तेले विसत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरोपतिर्भोक्ता ज्ञानगम्या पुरातनः शरीरभृतभृद्भोक्ता कपिलो भूरिदक्षिणः सोमो मृतः सोम पुरुषोत्तमः विनयो जय सत्यसन्धो सात्वकम्पतिः जीवो विनयितां साक्षे मुकुन्दो मितविक्रमः अम्भो निधिरनन्दात्मा महोदविषय्वन्तकः अजो महारस्वाभ्याभ्यो जितानेत्र प्रमोदनः आनन्दो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः देवादशेदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दः सुषेणात्मनकान्तके दुर्गकपिलगमनो युक्तचक्रगदाधरः वेदास्वम्भोजिता कृष्णो दृढसङ्कर्षणच्युतः वरुणो वरुणवृक्षा पुष्कराक्षो महामनाः भगवान् भगानन्दे वनमाल्ये हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुरतिसत्तमः शुरन्माकण्डपरशुद्धानुवाद्रविणप्रदः दिवसु सर्वदुर्भ्यासो वाचस्पतिरयो निजः विषामसामगसाम निर्वाणं द्विषजं दिशके सन्न्यासकृत्समसान्तो निष्ठाशान्ति परायणम् शुभाङ्गशान्तिदा स्रष्टा कुमुदा कुवन्यस्यः गोहि गोपतिर्भोक्ता वृषभाख्यो वृषाप्रियः अनिर्वाते निवृत्तात्मा संक्षिप्ताक्षमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपते श्रीमताम्बरः श्री
श्रीराश्रीषा श्रीविभासा श्रीनिधे श्रीविभात्मनः श्रीधरा श्रीकरा श्रेया श्रीमान् लोकत्रयाश्रयः शोषशृङ्गा सदानन्दो मन्दिरजमुतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तेच्छिनः संशयः ओजर्ना सर्वतश्चक्षो नरेशा शाश्वतस्थिरः भूषयो भूषणो भूतिर्विश्वकः स्वकर्णात्सनः अर्चिस्मानर्चिता कुम्भो विशुद्धात्मा विश्वधनः अनिरुद्धा प्रतिरथा प्रतिम्रोमितं विक्रमः कालनेमिनियाधीरा सौरिसूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशा यशभाग्यसिंहाकरिः कामदेवा कामपाला कामिकां तत्कृतागमः अनिर्देशवपुर्विष्णुर्विभुनं धनञ्जयः ब्रह्मण्य ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद्रामणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजामभोजगः महाक्रतुर्महाजज्वा महाजग्वा महाकविः सद्यस्तव प्रिया स्तोत्रं स्तुति स्तोत्रारणप्रियः पुरा पुरयिता पुण्या पुण्यकीर्तिरनामयः मनोजवसिद्धकरो वसुरेता वसुप्रदः वसुप्रभो वासुदेवो वसुर्वसुमनाकविः सद्गति सत्कृते सत्ता सर्वते सत्परायणः शूरसेनो जगुश्रेष्ठा सन्निवासा सुयामुनः भूताभासो वासुदेव सर्वासु किलयोन्ननः दर्पः दर्पदधुरो धुर्वोरथापराजितः विश्वमूर्ते महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः सदा मूर्तिः सदाननः एको नैकः सः भक्तिं यदत्पादमनुत्तमम् लोकबन्धो लोकोन्नाथो माधवो भक्तवत्सलः सुवर्णो वर्णयेमाङ्गो वराङ्गश्चन्द्रनाङ्गदे विरागापि समशून्यो धृताशीलश्चलश्चलः अमाने मानवो मान्यो लोकस्वामीति लोकधृतम् सुमेधायेन धन्या सत्कमेधाधराधरः तेजो वृषद्युतिधरः सर्वशस्त्रावृताम्बरः खड्गयो निग्रहो व्यग्रो नैव शृङ्गो गदागदः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविवेकपात् समावतो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभं वो लोकसाधङ्गः सुतन्तुस्तनुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृताग्रमः उद्भवः सुन्दरः शुम्भो रत्ननाभः सुलोचनः आर्गो वादनः शृङ्गे जयन्तः सर्वविद्यये सुवर्णो बिन्दुरक्षभ्यो सर्वभागेश्वरेश्वरः महारथो महाकर्त्रो महाभूतो
सुंदर कुंड पद्मन्याभावोनिरहन् अमृता स्वामृतभको सर्वज्ञ सर्वत्वमुखः सुलभ सुप्रदा सिद्धा सत्रोजे चतुर्थात्मनः यद्वद्वदुन्मनो स्वस्थः सानुराधनशोधनः सहस्रार्थे सप्तजीव सप्तैना सप्तवाक्खनः अमूर्तेरनकोचिन्त्व भयकृद्भयनाशनः अनुर्भुवकुशस्थूलो गुणभ्यो निगूढो महान् आदृता स्वदृता स्वस्य प्रापन् स्वभंसवर्धनः भारगद्गदिता योगी योगीशा सर्वकामदः आश्रमश्रवणक्षाम सुपर्णो वायुवाहनः धनुर्धरो धनुर्भेदो धन्वदमयितात्मः अपराजिता सर्वसरो नियन्ता नियमयमः सत्त्ववान् सात्विका सत्य सत्यधर्मपरायणः अभिप्राय प्रिया घोरा प्रियकृतिवर्धनः विहाय सकले ज्योते सुरुचे उत दिग्भुः रवि विरोचन सूर्य सविता रविलोचनः अनंत उत बुद्भोक्ता सुखद्वलय जगदः अनिर्भिन्ना सकामस्य लोकाधिष्ठानम् अद्भुतः सनातनतनः कपिलव्ययः स्वस्ति स्वस्ति कुस्वस्ति स्वस्ति गुस्वस्ति दक्षिणः अर्वग्रकुण्डले चक्रे दीपिकायोजितशासनः शब्दातिशब्दशः शिशिरात् सर्वदिक्करः आतुराप्रेषणो दक्ष्व दक्षिणाक्षमिहाम्बरः विद्वत्तमोऽभितभया पुण्यश्रवणकीर्तनः उत्तारुणदुष्कृतिया पुण्यादुःस्वप्ननाशनः विराहारक्षणसन्तो जीवनः पर्यवस्थितः अनन्तरूपानन्तश्रीर्जितं मध्यरूपयापः चतुरस्त्वगवेदात्मा विधिष्वव्याधिस्वदिशः अनादिर्भुर्भुवो लक्ष्मी सुगिरो रुचिराङ्गदः जन्मो जन्मजन्मादि भीमोऽपि पराक्रमः आधारनिलयोद्धाता पुष्पहासप्रजाकरः ऊर्ध्वरसत्पदाचार प्रणतप्रणतपनः प्रमाणं प्राणनिर्यय प्राणजीवनः तत्त्वं तत्त्वं विदग्धात्मा जन्ममृत्युजरात्रिणः बोधो वा स्वस्पदस्ताद सविता पितामहः यज्ञ यज्ञपते यज्वा यज्ञान्वो यज्ञम्बाहनः यज्ञां यज्ञज्ञे यज्ञाम्बो यज्ञसाधनः यज्ञां तत्कृत्यज्ञगुह्या मन्नमन्नादमेव च आत्मयो ये स्वयं जातो वैखानः सामगायनः देवके नन्दनः स्रष्टा कीसपापनाशनः शङ्करो नन्दके चक्रे साङ्गधन्वागदात्मनः रथाङ्गपाणिरौषभ्यां सर्वप्रहरणायुधः सर्वप्रहरणायुधो नमैते वनमाये गदेशान्ये सन्ति चक्रे च नन्दके श्रीमन्नारायणो विष्णुर्वासुदेवो विरक्षतो वनमाये गदेशान्ये सन्ति चक्रे च नन्दके श्रीमन्नारायणो
विष्णुर्वासुदेवो विरक्षतु वनमार्गे गते सारङ्गे सङ्के चक्रे च नन्दके श्रीमन्नारायणो विष्णुर्वासुदेवो विरक्षतु त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देव कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्री राम जय जय राम श्री राम जय जय राम श्री राम जय जय राम श्री राम जय श्री राम जय जय राम श्री राम जय जय राम श्री राम जय श्री राम जय जय राम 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 श्री राम जय जय राम। अभी कार्य